श्री गणपति अथर्वशीर्षम्। ओम श्री गणेशाय नमः। ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवान् सस्तनुभिः व्यसेम देवहितं यदायु। ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षर्योरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवदातारम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाग्मय त्वं चिन्मय त्वं आनंदमय त्वं ब्रह्ममय त्वं सच्चिदानन्दादिद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्व तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मास्तं विष्णु तं रुद्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमा स्तं ब्रह्म भूर्भुवस्वरो गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण रुद्रम एतद्वम् अनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वारः शान्तरूपं बिन्दुरुत्तररूपं नादः संधानं स ओम संहिता संधिः शेषा गणेश विद्या गणक ऋषिः निचृत गायत्री छंदः गणपति देवता। ओम गम गणपते नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुरस्तं पार्श्वं कुशधारिणं रदं च वर्धं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं सर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्याङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टियादौ प्रकृते पुरुषात् परम् एयं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो वातप्रतये नमो गणपते नमो प्रथम पते नमस्ते अस्तु लंबोदराय कवि एकदंताय विघ्ननाशिने शिवसुताय श्री वरदमूर्तये नमः। एतदथर्वशीर्ष योधीते स ब्रह्म भुव्याय कल्पते स सर्वविघ्नेन बाध्यते स सर्वतः सुखमेगते स पंचमहापापात् प्रमुच्यते। सायं धियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुजानो अपापो भवति धर्मार्थ काम मोक्षं च विन्दति। इदमथर्वशीर्षं न देयं यदि मोह दास्यति स पापीयान् भवति सहस्रवर्तनात् येयं काममधीते तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यान् मनस्वं जपति स विद्यावान् भवति। इथर्वर्णवाक्यं ब्रह्माद्यावरणं विधात् न बिभेति कदाचनेति यो दुर्वाङ्कर यजति स वैष्णववर्णोपमो भवति यो लाज्यर्यजति स यशोवान् भवति स मेघावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलं भवाप्नोति य साज्यसमिद्यभिर्यजति स सर्वलभते अष्टो ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानन्दां प्रतिमा शिवसन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविज्ञात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद भवति स सर्वविद भवति येयं वेद इतप्युनेष्यत। ओम सनावतु सनौ भुनक्तु स वीर्यं करवावहे तेजस्विनावधीतमस्तु मा विद्विषावहे। ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवान् सस्तनुभिः व्यसेम देवहितं यदायुः। ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षर्योरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति।